फर्स्ट सेकंड थर्ड सेकंड भवतः अस्ति वा? तो महाराज प्रथमः परिच्छेदः ग्रन्थारम्भे निर्विघ्नेन प्रारीक्षितपरिसमाप्तिकामः वाङ्मयाधिकृततया वाग्देवतायाः साम्मुख्यम् आदत्ते। ग्रन्थारम्भे ग्रन्थस्य उपक्रमे प्रारम्भस्य प्रसंगे किं करोति? वाग्देवतायाः साम्मुख्यम् आधत्ते। वाग्देवतायाः साम्मुख्यं नाम किम्? आभिमुख्यं, सान्निध्यं। सन्निधिम् आधत्ते नाम जनयति, निष्पादयति। वाग्देवता नाम सरस्वती। सरस्वत्याः सान्निध्यं निष्पादयति। किमर्थं न कः करोति? निर्विघ्नेन प्रारीप्सितपरिसमाप्तिकामः। विघ्नराहित्येन प्रारीप्सितपरिसमाप्तिकामः। प्रारीप्सितं नाम प्रारब्धुम् इष्टम्। आरब्धुम् इष्टं यदस्ति तत् प्रारीप्सितम्। यथा कर्तुम् इष्टं चिकीर्षितं भवति, द्रष्टुम् इष्टं दिदृक्षितम्। एवं प्रारब्धुम् इष्टं प्रारीप्सितम्। प्रारीप्सितः अयं ग्रन्थः। साहित्य दर्पणनामकः ग्रन्थः सम्प्रति प्रारीप्सितः अस्ति। तस्य विघ्नराहित्येन परिसमाप्तिः आवश्यकी अस्ति। सामान्यतः किं भवति? यत्किञ्चित् लेखनार्थं वयं प्रवृत्ताः अपि तस्य सम्यक् पूर्तिं कर्तुं न पारयामः, मध्ये एव त्यजामः। तदा चेत् किं भवति? ग्रन्थः मध्ये स्थगितो भवति। प्रारीप्सितस्य ग्रन्थस्य विघ्नराहित्येन समाप्तिः अस्तु इति कारणात् मङ्गलाचरणं क्रियते वस्तुतः। प्रारीप्सितपरिसमाप्तिकामः, कामः इच्छा इत्यर्थः। प्रारीप्सितस्य ग्रन्थस्य परिसमाप्तेः कामः यस्य सः प्रारीप्सितपरिसमाप्तिकामः अयं ग्रन्थकारः इत्यर्थः। अयं ग्रन्थकारः वाग्देवतायाः साम्मुख्यम् आधत्ते। वाग्देवता नाम सरस्वती, सरस्वत्याः सान्निध्यं निष्पादयति सम्प्रति। किमर्थं सरस्वत्याः एव सान्निध्यं निष्पादयति? वाङ्मयाधिकृततया। वाङ्मयस्य अधिकृता अस्ति, अधिकारिणी अस्ति सरस्वती। वाग्देवता इत्युच्यते वाक् अधिराज्ञी सरस्वती भवति। इदानीं ग्रन्थरचना नाम तत्र वाक्येव पूर्णतया भवेत्, वाक्सिद्धिः स्यात्, अन्यथा ग्रन्थरचना न शक्यते। वाचां राज्ञी भवति सरस्वती। सरस्वत्याः स्तुतिः क्रियते। सरस्वती सम्बन्धि कार्यमेव एतत् ग्रन्थनिर्माणकार्यं। सरस्वत्याः अनुग्रहः न भवति चेत् वाक्सिद्धिः न भवति। तस्मात् वाङ्मयाधिकृतत्वात् सरस्वत्याः वाङ्मयाधिकारित्वम् अस्ति इति कारणात्। वाङ्मयं नाम सकलवाक् प्रपञ्चः। शास्त्रं भवतु, स्मृतिः, पुराणं, काव्यम्, अस्माकं भाषणं, किञ्चित् वाक् रूपेण यद्यद् दृश्यते
शब्दार्थरूपेण यद्यद् दृश्यते तत्सर्वं वाङ्मयम् इत्युच्यते। वाङ्मयाधिकारिणी सरस्वती तस्याः सान्निध्यं निष्पादयति सम्प्रति अयं ग्रन्थकारः प्रारिप्सितस्य अर्थस्य सम्यक् परिसमाप्त्यर्थम्। मङ्गलं किं करोति? वाग्देवतायाः सान्निध्यं कर्तुं तस्याः स्तुतिं करोति। शरदिन्दुसुन्दररुचिः चेतसि सा मे गिरां देवी अपहृत्य तमः सन्ततम् अर्थान् अखिलान् प्रकाशयतु। गिरां देवी अखिलान् अर्थान् प्रकाशयतु। गिरां देवी, गीः गिरौ गिरः इति शब्दः अस्ति खलु। गीः नाम वाक्। गिरां देवी वचसाम् अधिदेवता सरस्वती अखिलान् अर्थान् सकलान् विषयान् प्रकाशयतु, दर्शयतु, द्योतयतु। सरस्वती गिरां देवी कीदृशी इति दर्शयति। शरदिन्दुसुन्दररुचिः गिरां देवी। शरदिन्दुः नाम शरत्कालेन चन्द्रः शरदिन्दुः। शरत्कालीन चन्द्रः अत्यन्तं शुभ्रः दृश्यते इत्यस्ति। यतोहि मासत्रयं यावत् वृष्टिकालः प्रवर्तते। वृष्टिकाले मेघावरणं भवति। तस्मात् कारणात् रात्रौ चन्द्रः सम्यक् न प्रकाशते। शरत्काले प्राप्ते सति मेघाः अपगच्छन्ति। एवं मासत्रयपर्यन्तम् अप्रकाशमानः चन्द्रः मेघाः न सन्ति इति कारणात् सम्प्रति अत्यन्तं शुभ्रतया प्रकाशते शरत्काले। तस्मात् शरच्चन्द्रः सुप्रसिद्धः। शरच्चन्द्र इति नामकरणमपि दृश्यते भवति। शरच्चन्द्र, शरदिन्दुः शुभ्रः इत्यर्थः। अत्यन्तं सः विघ्नतः दूरमागतः, विघ्नात् मुक्तः शरच्चन्द्रः। शरदिन्दुसुन्दररुचिः, रुचिशब्दस्य अर्थः कान्ति। रुचदीप्तौ इति कश्चन धातुः अस्ति, तथा व्युत्पन्नशब्दः रुचिः। रुचिशब्दस्य टेस्ट् इत्यप्यर्थः अस्ति, इण्टरेस्ट् इत्यपि अर्थः रुचिः। अभिरुचिः इत्युच्यते। अभिरुचिः अत्र रुचिः कान्तिः, प्रकाशः, तेजः। शरत्कालीन चन्द्रवत् रुचिः यस्याः अस्ति सा। सरस्वत्याः वर्णः कीदृशः इत्युच्यते? श्वेतवर्णः। शरत्कालीन चन्द्रः अपि शुभ्रः खलु, श्वेतवर्णीयः। शरदिन्दुसुन्दरकान्तिमती। शरत्कालीनचन्द्रस्य यादृशी सुन्दरकान्तिः भवति तादृशसुन्दरकान्तिमती एषा गिरां देवी सरस्वती। या कुन्देन्दु तुषारहारधवला। श्वेतवर्णं वर्णयितुं कुन्दपुष्पं नाम मल्लिकापुष्पं, पुनः तुषारहार इत्यादुदाहरणं तत्र प्रदत्तं। तत्र शरच्चन्द्रः स्वीकृतः। सरस्वत्याः श्वेतवर्णः प्रसिद्धः एव। शरत्कालीन चन्द्रस्य चन्द्रवत् सुन्दरकान्तिमती। पुनः तादृशी गिरां देवी सरस्वती मे चेतसि, मे चेतसि मम मनसि। चेतस् शब्दः मनः इत्यस्मिन् अर्थे अस्ति खलु। चेतः, चेतसि, चेतांसि, मनः। चेतसि मनसि, मे चेतसि मम चित्ते सन्ततं तमः अपहृत्य। सन्ततं नाम व्याप्तं,
संततं व्याप्तं तमः अंधकारम् अपहृत्य दूरीकृत्य अखिलान् अर्थान् प्रकाशयति। ग्रंथकरणात् पूर्वं ग्रंथकर्तुः एतत् इत्थमेव इति 100% स्पष्टता नास्ति। मध्ये मध्ये किञ्चित् अज्ञानावरणमस्ति, अंधकारः किञ्चिदस्ति। अंधकारस्य किं लक्षणं? स्थितस्य पदार्थस्य आच्छादनम् अंधकारस्य लक्षणं। प्रकाशस्य किं लक्षणं? स्थितस्य पदार्थस्य यथावत् द्योतनं प्रकाशनं प्रकाशस्य लक्षणं। तस्मात् ज्ञानं प्रकाशेन साकं किमुच्यते? उपमीयते। ज्ञानं प्रकाशः इत्युच्यते, अज्ञानम् अन्धकारः इत्युच्यते। यतोहि अन्धकारस्य धर्मः स्थितस्य पदार्थस्य आच्छादनं, तेन कन्फ्यूषन् उत्पद्यते। अज्ञानं मोहः, मोहान्धकारः। मम चित्ते तमः अस्ति, अज्ञानमस्ति। तत् तमः अपहृत्य दूरीकृत्य अखिलान् अर्थान् प्रकाशयतु वाग्देवी। शरत्कालेन चन्द्रः किं करोति? मासत्रयं यावत् वृष्टिकालः प्रवर्तते। वृष्टिकाले मेघावरणं वर्तते इति कारणात् चन्द्रः न प्रकाशते। तस्मात् कारणात् रात्रौ अन्धकारः सर्वत्र व्याप्तः तिष्ठति। मेघः यदा अपगच्छति तदा किं भवति? चन्द्रः पूर्णतया प्रकाशते। चन्द्रप्रकाशे प्राप्ते सति किं भवति? रात्रिकालेऽपि अन्धकारः दूरं गच्छति। तस्मात् तादृशः दृष्टान्तः अत्र प्रदत्तः। शरदिन्दुसुन्दर रुचिः गिरां देवी। रात्रिकाले अंधकारं दूरीकरोति चन्द्रः, स्पेशली शरच्चन्द्रः। दिवाकाले तु सूर्यः करोति। अस्माकं दिवाकाले न आवश्यकं, रात्रिकाले टार्च् आवश्यकं खलु। शरच्चन्द्रः, एषा वाग्देवता अपि शुभ्रा अस्ति खलु। शुभ्रवर्णस्य धर्मः कः? अंधकारस्य निवारणं। चन्द्रकान्तिः अपि तथैव। शुभ्रकान्तिः रात्रौ अंधकारं निवारयति। स्वात् अखिलान् अर्थान् प्रकाशयतु। सर्वान् अर्थान् नाम विषयान् प्रकाशयतु, द्योतयतु, दर्शयतु। एतदित्थमेव इति ग्रन्थकाले किं लिखेत्, अग्रे किं स्यादिति मोहः, कन्फ्यूषन् न भवेत् इत्यर्थः। एतदित्थमेव स्पष्टतया लेखनं प्रवर्तेत। अग्रे विघ्नः न भवेत्। अज्ञानेन ग्रन्थः क्रियते चेत् किं भवति? मिस्गैडेन्स् भवति। ग्रन्थं ये पठन्ति ते बुद्धिमन्तः सन्ति चेत् एनं निन्दन्ति। कीदृशं ग्रन्थं कृतवान्, मूर्खः अस्ति। पुनः ये ज्ञातुं न शक्नुवन्ति ते मिस्गैडेन्स् प्राप्य यत्किञ्चित् जानन्ति। तस्मात् ग्रन्थकारः ग्रन्थकरणकाले विचिन्त्य सम्यक् पर्यालोच्य ग्रन्थं कुर्यात्। तदर्थं देवतानुग्रहः अपि आवश्यकः। मानुषप्रयत्नः इति कश्चन भागः, दैवानुग्रहः इति कश्चन भागः। द्वयोः मेलने सति कार्यस्य पूर्णता। मनुस्मृतौ उच्यते वृष्टिः दैवेन कार्यते। वृष्टौ जागतायां बीजावापः क्रियते खलु, तत्र पुरुषप्रयत्नः। वृष्टिः दैवेन भवति। वृष्टौ प्राप्तायां बीजावापः पुरुषप्रयत्नेन कार्यते। ततः कृषिकार्यं सम्यक् भवति। दैवमेव सर्वं कुर्यात् चेत् न भवति।
बीजक्षेपार्थं दैवं किमपि कार्यं न करोति, इन्द्रः नागच्छति, वृष्टिप्रदानार्थम् इन्द्रः आगच्छति, अथवा अस्माकं प्रयत्नेन एव वृष्टिं वयं निष्पादयामः इति चेदपि न भवति। अस्मिन् काले काञ्चित् वृष्टिम् उत्पादयति वैज्ञानिकाः, किन्तु पर्याप्ता वृष्टिः न भवति। दैवानुग्रहः अपि आवश्यकः। तस्मादयं ग्रन्थकारः कथं कुर्वन्नस्ति, शरदिन्दुसुन्दररुचिः, शरत्कालीन चंद्रवत सुंदर शुभ्र कांतिमती सा गिराम देवी, सा वाग अधिराज्ञी सरस्वती मे चेतसि मम चित्ते संततम व्याप्तम तमः अज्ञानम अंधकारम अपहृत्य दूरीकृत्य अखिलान अर्थान प्रकाशयति, अखिलान अर्थान दर्शयति। अर्थः नाम अत्र विषयः इत्यर्थः। अर्थशब्दस्य बहवः अर्थाः सन्ति, अत्र विषयः। अखिलान् अर्थान् प्रकाशयति। तत्र शरदिन्दुसुन्दररुचिः इत्यत्र शरदः इन्दुः शरदिन्दुः इति षष्ठीतत्पुरुषसमासः भवति। भवतां व्याख्याग्रन्थे अस्ति। शरदः इन्दुः शरदिन्दुः, शरदिन्दोः सुंदरा रुचिः इव रुचिः यस्याः सा, बहुव्रीहि समासः। मृगाक्षी इत्यादि किं क्रियते अस्माभिः, मृगस्य अक्षिणी इव अक्षिणी यस्याः सा, मृगस्य अक्षिणी इव अक्षिणी यस्याः अस्ति सा मृगाक्षी। शरदः इन्दुः शरदिन्दुः, शरदिन्दोः सुंदरा रुचिः इव रुचिः, रुचिः नाम कान्तिः, शरत्कालीन चंद्रस्य कान्तिः इव कान्तिः यस्याः अस्ति सा सरस्वती। बहुव्रीहि समासः अस्ति। तद् परीक्षायां तदा तदा पृच्छति। भवताम् अन्तिमपरीक्षा यदा भवति तदा अस्य समासः भवितुमर्हति। शरदिन्दुसुन्दररुचिः इत्यत्र विग्रहं प्रदर्शयत। भवतां व्याख्याग्रन्थे अस्ति शरदः इन्दुः शरदिन्दुः, शरदिन्दोः सुन्दरा रुचिः यस्याः सा, शरदिन्दुसुन्दररुचिः। शरत्कालीन चंद्रवत कांतिमती सा गिराम देवी, सा सरस्वती, संततम तमः मे चेतसि मम मनसि चित्ते संततम व्याप्तं तमः अपकृत्य दूरीकृत्य अज्ञानं दूरीकृत्य अखिलान् अर्थान् प्रकाशयति, सर्वान् विषयान् द्योतयतु दर्शयतु। एवं मंगलाचरणं कृतः। उपमालङ्कारः अस्मिन् श्लोके विद्यते। शरदिन्दोः सुन्दरा रुचिः इव रुचिः यस्याः सा इत्यत्र उपमालङ्कारः अस्ति। बहुत सुन्दरी रुचिः। मंगलश्लोकः अत्र सरस्वत्याः स्तुतिः जाता। एवं स्तुत्या प्रसन्नीभूता वाग्देवता एतस्य ग्रन्थकारस्य कृते साहाय्यम् आचरति करोति। तेन सः अयं ग्रन्थकारः समीचीनं कञ्चन ग्रन्थं निर्मातुं पारयति। इदानीं ग्रन्थरचना अग्रे प्रवर्तते। किं? हाँ
तत्तु भवति न क्लेशः तथा किमपि नास्ति एवं केचित् कुर्वन्ति एवं तस्य अवतरणिका इति नाम तस्याः ग्रन्थे ग्रहणं न भवति अवतरणिका इत्युच्यते रसगङ्गाधरग्रन्थं भवन्तः पश्यन्तु स्पष्टतया ज्ञायते सः ग्रन्थे न स्वीक्रियते अवतरणिका नाम अग्रे किम् अस्ति इति दर्शयति इदानीं नेक्स्ट् किम् उच्यते सम्प्रति किं क्रियते विश्वनाथेनैव लिखितं किन्तु तेन चिकीर्षितः यः ग्रन्थः तत्र न गण्यते ग्रन्थे न गण्यते अवतरणिकां सर्वत्र करोति एवम् आह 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 इति सर्वत्र अस्ति खलु अग्रे पुनः अस्ति पश्यतु अवतरणिका इत्युच्यते प्रथमं यदुच्यते अस्य ग्रन्थस्य काव्याङ्गतया काव्यफलैरेव फलवत्वमिति काव्यफलान्या अग्रिमकारिकायां किमुच्यते तस्य दृष्ट्या सा कारिकायाः विवरणं ग्रन्थ तस्य दृष्ट्या किन्तु अस्माकं सम्यक् ज्ञानमस्तु तत्र किमुच्यते इति स्पष्टतया ज्ञानमस्तु इति कारणात् ग्रन्थकारः मध्ये मध्ये सूचीवाक्यं दर्शयति सूचीरूपेण अस्ति अवतरणिका अस्य ग्रन्थस्य काव्याङ्गतया एषः ग्रन्थः काव्याङ्गं भवति काव्यस्य अङ्गं काव्यं प्रधानं कविभिः क्रियमाणं यत् काव्यमस्ति तत् काव्यमेव प्रधानं काव्ये किम् अस्ति काव्यस्य लक्षणं स्वरूपं काव्ये अन्ये अंशाः के सन्ति कथं काव्यं कर्तव्यं काव्यप्रयोजनं किम् इत्यादिकं दर्शयितुम् एषः ग्रन्थः प्रवर्तते काव्यं प्रधानं काव्यस्य विवरणार्थं प्रवृत्तः अयं ग्रन्थः काव्यविवरणार्थं प्रवृत्तः तस्मात् अयं दासः काव्यमेव बास् भवति यथा वेदः प्रधानः तस्य अर्थस्य सम्यक् प्रतिपादनाय अङ्गभूतानि शास्त्राणि प्रवृत्तानि व्याकरणादि षट्शास्त्राणि इत्युच्यन्ते खलु शिक्षा व्याकरणं छन्दः निरुक्तं ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः अङ्गभूतानि शास्त्राणि अङ्गं नाम पार्ट् प्रधानं न इत्यर्थः देहः अखण्डः देहस्य किञ्चित् पार्ट् भवति एव एषः ग्रन्थः काव्यस्य अङ्गम् इति कारणात् इत्यर्थः अस्य ग्रन्थस्य काव्याङ्गतया एषः अस्य ग्रन्थस्य काव्याङ्गत्वम् अस्ति तेन कारणेन काव्यफलैरेव फलवत्वं काव्यफलानि यानि सन्ति काव्यस्य प्रयोजनानि यानि सन्ति तैः प्रयोजनैः एव अस्य ग्रन्थस्यापि प्रयोजनं सिद्ध्यति काव्यप्रयोजनानि सन्ति खलु काव्यस्य यानि प्रयोजनानि सन्ति तानि प्रयोजनानि एव अस्य ग्रन्थस्यापि प्रयोजनानि
ग्रन्थकारः ज्ञापयन् अस्ति अस्य ग्रन्थस्य किं फलं लक्ष्यं किम् उद्देशः कः ग्रन्थः त्वया क्रियते अस्य ग्रन्थस्य किं फलम् इति केचित् पृष्टवन्तः तदा एषः उक्तवान् मम ग्रन्थस्य पृथक् फलं किमपि नास्ति काव्यस्य यत् फलं तत् फलं मम ग्रन्थस्यापि फलं किमर्थं काव्यस्य अङ्गं मम ग्रन्थः कविभिः निष्पाद्यमानं काव्यमेव प्रधानम् काव्यस्य कानिचन फलानि सन्ति मीमांसाशास्त्रस्य किं फलम् अद्वैतादिशास्त्राणां किं फलं व्याकरणादिशास्त्राणाम् आत्यन्तिकं किं फलम् इति चेत् वेदस्य यत् फलं तदेव फलं किमर्थं तस्य अङ्गभूतानि शास्त्राणि स्वीयं प्रयोजनमिति नास्ति स्वप्रयोजनद्वारा वेदप्रयोजनम् एव निष्पादयन्ति शास्त्राणि तद्वदत्रापि काव्यस्य कानिचन फलानि सन्ति काव्यफलानि एव अस्य शास्त्रग्रन्थस्यापि फलानि भवन्ति काव्यफलैः एव फलवत्वम् अस्य ग्रन्थस्य एषः ग्रन्थः काव्यफलैः फलवान् भवति स्वकीयं पृथक् भिन्नं फलमिति नास्ति यतोहि साहित्यशास्त्राध्ययनेन काव्यस्य लक्षणादिकं सम्यक् ज्ञात्वा कश्चन जनः काव्यास्वादं बहु सम्यक्तया कर्तुं पारयति काव्यस्य सम्यक् आस्वादनेन काव्यफलं सम्यक् लभ्यते तर्हि काव्यफलस्य सम्यक् प्राप्तौ साहाय्यमाचरति अयं ग्रन्थः तर्हि अस्य ग्रन्थस्यापि पार्यन्तिकं फलं किं जातं काव्यफलमेव तदेव उक्तवान् अस्य ग्रन्थस्य काव्याङ्गतया काव्यफलैः एव फलवत्वम् इति कारणात् काव्यफलान्याः इदानीम् अस्य ग्रन्थस्य फलमुक्त्वा तदेव फलं काव्यफलरूपेण उच्यते चेत् सम्यक् न भवति दुरुक्तिर्भवति वृथा तस्मात् द्वयमपि मेलयित्वा निरूपयति अस्य ग्रन्थस्य फलं काव्यफलमेव खलु तस्मात् काव्यफलानि कथयेत् सम्प्रति काव्यफलानि आह चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यतस्तेन तत्स्वरूपं निरूप्यते चतुर्वर्गफलप्राप्तिः चतुर्वर्गः नाम ज्ञायते वा चतुर्वर्गः चत्वारः पुरुषार्थाः ये सन्ति तेषां समूहः चतुष्टयम् इति यदुच्यते चतुष्कम् तस्य चतुर्वर्गः इति नाम त्रिवर्गः नाम धर्मः अर्थः कामः येषां समूहस्य त्रिवर्गः इति नाम मोक्षः अपि स्वीक्रियते चेत् चतुर्वर्गः चतुर्वर्गफलप्राप्तिः भारतीयसंस्कृतेः भारतीयजीवनमार्गस्य संक्षिप्तं स्वरूपं चत्वारः पुरुषार्थाः धर्मः अर्थः कामः मोक्षः एतानि चत्वारि विहाय किमपि नास्ति अत्र चतुर्विधपुरुषार्थप्राप्ति अस्मदस्मत् योग्यतानुसारेण अस्मदस्मत् स्तरानुसारेण वयं तं पुरुषार्थं प्राप्तुम् इच्छामः स्तराः भिन्नाः जगति अधिकारभेदः इति शास्त्रे उच्यते अधिकारभेदः योग्यताभेदः अस्ति तस्मात् भिन्नाः जनाः भिन्नपुरुषार्थप्राप्त्यर्थं प्रवर्तमानाः सन्ति चतुर्वर्गफलप्राप्तिः सुखात् आयासं विना श्रमं विना इत्यर्थः महान्तं श्रमं कठिन श्रमं विना एव केषां
अल्पधियाम् अपि अल्पबुद्धिमतामपि येषां बुद्धिः महती तीक्ष्णा चतुरा नास्ति मंदबुद्धयः इति उच्यन्ते तेषामपि आयासं विना कठिनश्रमं विना एव चतुर्वर्गफलप्राप्ति येषां बुद्धिः अत्यन्तं तीक्ष्णा अस्ति ते तु वेदशास्त्रादिद्वारा पुरुषार्थज्ञानं प्राप्नुवन्ति किन्तु येषां वेदशास्त्रादिषु बुद्धिः न प्रवर्तते तेषां तावत् तैक्ष्ण्यं नास्ति तस्मात् ते शास्त्रादिद्वारा ज्ञानं प्राप्तुं नार्हन्ति ते अल्पधियः मन्दबुद्धयः अल्पधीः अल्पधियौ अल्पधियः इति शब्दः मन्दबुद्धयः जनाः इत्यर्थः षष्ठ्यामस्ति अल्पधियामपि मंदबुद्धीनां जनानाम् अपि सुखेन एव चतुर्वर्गफलप्राप्तिः काव्यादेव भवति काव्यभिन्नेन मार्गेण न भवति इत्यर्थः अल्पबुद्धीनामपि सुखेन पुरुषार्थलाभः केवलं काव्यात् जगति शास्त्रेण भवतु शास्त्रेण न भवति शास्त्रेण पुरुषार्थज्ञानं भवति कथं भवति श्रमपूर्वकं भवति सुखादित्युक्तम् अस्माभिः केवलं काव्यात् धर्मार्थकाममोक्षेषु वैचक्षण्यं कलासु च पूर्वस्मिन् वर्षे भवद्भिः दृष्टमासीत् धर्मार्थकाममोक्षेषु वैचक्षण्यं धर्मे अर्थे कामे मोक्षे च वैचक्षण्यं प्रावीण्यं नैपुण्यं करोति काव्यं तदेव उक्तम् बुद्धिमन्तः ये सन्ति ये मेधाशक्तिमन्तः धारणाशक्तिमन्तः ये सन्ति ते वेदशास्त्रादिद्वारा प्राप्नुवन्ति किन्तु तादृशाः अत्यल्पाः जगति अति अल्पाः जनाः पर्सेण्टेज् कुर्मः चेत् किमपि पायिण्ट् पर्सेण्टेज् लभ्यते 1% जनाः अपि न सन्ति जगति विद्यमानान् सर्वान् गणयामः चेत् 1% जनाः अपि न सन्ति वेदशास्त्रद्वारा पुरुषार्थज्ञानं प्राप्तुं शक्ताः अथवा प्राप्तुं प्रवृत्ताः जनाः न सन्ति सामान्यानां जनानां कृते कश्चन मार्गः आवश्यकः खलु अधिकाः सन्ति तत्र काव्यं प्रवृत्तं तत्कारणादेव महाभारतादिग्रन्थाः अपि विरचिताः सन्ति सामान्यानां कृते बोधयति परिणतबुद्धयः ये भवन्ति महाजनाः तेषां वेदशास्त्राद्वारा भवति काव्यादेव भवति तेन कारणेन तत्स्वरूपं निरूप्यते काव्यस्य स्वरूपं तत्स्वरूपं नाम काव्यस्वरूपं निरूप्यते अग्रिमग्रन्थे अत्र काव्यस्वरूपं निरूप्यते यतोहि काव्यादेव अल्पबुद्धीनामपि कठिनश्रमं विना एव पुरुषार्थफलप्राप्ति पुरुषार्थफलं विना फलान्तरं जगति न विद्यते चत्वारः पुरुषार्थाः तदर्थमेव सर्वे प्रवृत्ताः चतुर्वर्गफलप्राप्तिः सुखादल्पधियामपि काव्यादेव यस्मात् कारणात् काव्यादेव अल्पबुद्धीनामपि पुरुषार्थप्राप्तिः अस्ति ततः तस्मात् कारणात् तत्स्वरूपं काव्यस्वरूपं निरूप्यते अत्र सम्यक् प्रतिपाद्यते मया अस्मिन् ग्रन्थे सम्यक् प्रतिपादनं क्रियते स एव अर्थं विवृणोति
चतुर्वर्ग फल प्राप्तिरिहि काव्यतः रामादिवत् प्रवर्तितव्यं न रावणादिवत् इत्यादि कृत्याकृत्य प्रवृत्ति निवृत्त्युपदेशद्वारेण सुप्रतीतैव। चतुर्वर्ग फल प्राप्तिः अत्र चिन्तनीयं बहु अस्ति। अग्रे अस्ति, अग्रे चतुर्वर्ग फल प्राप्ति काव्यात् कथं भवति इति दर्शयति। पुरुषार्थ प्राप्ति काव्यात् कथं भवति। चतुर्वर्ग फल प्राप्ति नाम प्रधानतया धर्मे अर्थे कामे मोक्षे च किञ्चित् नॉलेज विजडम् इति यदुच्यते ज्ञानं बोधः तस्य निष्पादनं भवति। वेदान्तशास्त्राध्ययनेन मोक्षः सिद्ध्यते वा? मोक्षः साक्षात् लभ्यते वा? न लभ्यते। मीमांसाशास्त्रस्य जैमिनिसूत्राणां कंठस्थीकरणेन स्वर्गः कस्यचिदपि न लभ्यते। शङ्करभाष्यस्य प्रवचनेन मोक्षः न सिद्ध्यति। तर्हि शङ्करभाष्यादीनां किं प्रयोजनम् इति चेत् मोक्षे व्युत्पत्तिः लभ्यते। मोक्षस्य विषये व्युत्पत्तिः बोधः समीचीनज्ञानं जनयति ग्रन्थः। तावदेव कार्यं करोति खलु। प्राक्टिकल् इति भिन्नमेव अस्ति। काव्यमपि इत्थमेव करोति। जीवनविवेकं जनयति। धर्मे अर्थे कामे मोक्षे च बोधं जनयति। तदेव धर्मार्थकाममोक्षेषु वैचक्षण्यं प्रावीण्यं जनयति। भामः बहु पूर्वमेव उक्तः। ततः पूर्वं नाट्यशास्त्रेऽपि अस्ति। धर्मार्थकाममोक्षेषु सामान्यानां कृते अपि व्युत्पत्तिः अस्तु इति कारणादेव नाट्यशास्त्रं विरचितं। नाट्यशास्त्रे अस्ति। तदेव काव्ये उक्तं। ततः भिन्नं फलं वक्तुं न शक्यं। ततः भिन्नं फलं किं वा जनयतु ग्रन्थः जगति। जनयित्वा वा किं सिद्ध्यति। पुरुषार्थ भिन्नं फलं कः ग्रन्थः जनयति जगति। कोऽपि ग्रन्थः न जनयति। शङ्करभाष्यमपि न जनयति, जैमिनिसूत्रमपि न जनयति। पुरुषार्थ भिन्नं फलं नास्ति। तस्मात् पुरुषार्थफलमेव महत्फलं। तत्फलं जनयन्ति व्युत्पत्तिद्वारा काव्यानि अपि। तस्य संक्षेपेण सह निरूपणं कृतवान्। बोधः कथं, जीवनविवेकः, जीवनबोधः कथं लभ्यते काव्यात्। रामादिवत् प्रवर्तितव्यं न रावणादिवत्। समग्र रामायण ग्रन्थस्य ज्ञानेन किं लभ्यते। जीवनार्थं जीवनं यदि कुर्मः रामादिवत् जीवनं वयं कुर्मः तेन श्रेयः लभ्यते। रावणादिवत् न। रामादिवत् प्रवर्तितव्यं। रामादिवत् प्रवृत्तिः जीवने करणीया। रावणादिवत् प्रवृत्तिः न करणीया। आदिशब्देन काव्ये वर्ण्यमानाः अथवा वर्णिताः श्रेष्ठाः एकेपि स्वीकर्तुं शक्याः। युधिष्ठिरः राम एव स्वीकार्यः इति नास्ति। रघुः, अजः इत्याद्याः महाजनाः अपि सन्ति। अन्येऽपि महान्तः काव्ये वर्णिताः। रामादि तद्वज्जीवनं कर्तव्यम्। तेषां जीवनम् अत्यन्तं शुद्धं, तत् पुरुषार्थमयं जीवनं। तथा जीवनं कर्तव्यं, न रावणादिवत्। रावणादिवत् जीवनं न कर्तव्यम्। प्रायशः अस्माभिः ज्ञायते नीतिकथाः उच्यन्ते खलु। नीतिकथाः
कथायाः अन्ते काचित् नीतिः स्फुरति, बोधः भवति, एवं भवेत्। रामायणस्यापि तथैव फलम्, महाभारतस्यापि तदेव फलम्। जगति सुखं न लभ्यते, सुखस्य स्थानं जगत् न भवति इत्यादि ज्ञानं महाभारततः लभ्यते। सुखस्य स्थानम् आत्मा एव, जगत् न भवति। जगति सुखान्वेषणं क्रियते चेत् तत् भ्रान्तं सुखं भवति। नारिकेलवृक्षः भवति, नारिकेलवृक्षस्य छायापि भवति। कश्चन नारिकेलफलं प्राप्तुकामः तत्र छायायां फलम् अन्विष्यति। छायायां फलं लभ्यते वा? पश्यतु, न लभ्यते। किमर्थं न लभ्यते? तत् फलस्य स्थानं न। फलं यत्र अस्ति तत्रैव गच्छन्ति चेत् फलं लभ्यते। यत्र फलं नास्ति तत्र सहस्रसूर्यैरपि अन्वेषणं क्रियतां फलं न लभ्यते, फलं नास्ति। एवं सुखं जगति नास्ति, आनन्दस्य स्थानम् आत्मा एव इति प्रधानं ज्ञानं जनयति महाभारतम्। तस्मात् महाभारतग्रन्थस्य प्रधानः रसः भवति शान्तरसः, प्रधानरसः शान्तरसः। महाभारते किं किं नास्ति। पुनः सुभाषितरत्नभाण्डागार नामकः कश्चन ग्रन्थः अस्ति, अस्माकं ग्रन्थालयेपि अस्ति, सुभाषितरत्नभाण्डागारः। तस्मिन् ग्रन्थे यावान् जीवनविवेकः लभ्यते, जीवनस्य सुष्ठु विवेकः बोधः लभ्यते, तावान् बोधः संस्कृतवाङ्मये अन्यत्र वाङ्मये वा अन्यस्मिन् एकस्मिन् ग्रन्थे न लभ्यते। कश्चन दर्शयितुं शक्तः चेत् वयं द्रष्टुम् अत्यन्तम् उत्साहिनः स्मः। कोऽपि शक्तः चेत् दर्शयतु। सुभाषितरत्नभाण्डागारे यावान् जीवनविवेकः लभ्यते ततः अपि आधिक्येन जीवनविवेकम् एकस्मिन् ग्रन्थे कश्चन दर्शयितुं शक्तश्चेत् दर्शयतु। भवत्सु कोऽपि अस्ति चेत् दर्शयतु। ये शङ्करभाष्ये भवति, आनयतु भाष्यम्। सुभाषितरत्नभाण्डागारम् अहमानयिष्यामि, शङ्करभाष्यं भवान् आनयतु, शङ्करप्रियः नास्ति। भागशः सर्वे प्रतिपादयन्तु, अखण्डशः प्रतिपादयतु। सर्वे मोक्षाधिकारिणः न सन्ति जगति, अल्पाः सन्ति। मोक्षाधिकारिणां कृते उक्तं शाङ्करभाष्यं, सर्वे मोक्षाधिकारिणः न। मोहनच्छा सः न रचितवान्। संस्कृतसाहित्ये वर्तमानानां श्लोकानां सङ्ग्रहं, सङ्गृहीताः श्लोकाः काव्यरूपाः, वेदरूपाः न शास्त्ररूपाः, अष्टाध्यायीरूपाः काव्यरूपाः। तावान् बोधः अन्यत्र न। जीवनविवेकः नास्ति। श्रीरामकृष्णः अपि ब्रह्मसूत्रभाष्यं न व्याख्यातवान्, ब्रह्मसूत्राणि स्वीकृत्य प्रवचनं न कृतवान्। काव्यमयीं कथाम् एकैकां उक्त्वा एव तत्त्वशास्त्रं प्रतिपादितवान् श्रीरामकृष्णः। काव्यमयी कथा, कल्पितकथा। अर्थात् पुरस्तात् स्थिताः श्रोतृजनाः यादृशाः विद्यन्ते तेषां स्तरः कीदृशः, योग्यता अर्हता कीदृशी इति दृष्ट्वा
वक्त्रा प्रवचनं कर्तव्यं भवति, सर्वत्र शास्त्रद्वारा एव बोधः कर्तव्यः इति यः आग्रहं करोति सः अभिज्ञः न भवति। यस्य यस्य यादृशः यादृशः मार्गः तस्य तस्य स एव मार्गः उचितः। जगति एकमूलिकाप्रयोगः नास्ति। एकमूलिकाप्रयोगः इति मन्त्रसिद्धो अस्ति। मन्त्रसिद्धिद्वारा कश्चन एकामेव मूलिका, मूलिका नाम रूट्, वृक्षस्य मूलिका भवति खलु, एका एव मूलिका। यः कोऽपि रोगः भवतु एका एव मूलिका, ज्वरः यत्किञ्चित् भवतु, कैंसर एड्स इत्यादि पर्यन्तम् एका सा एव मूलिका। मम अत्र पेन् भवति स्वीकरोतु, हे मम अत्र भवति स्वीकरोतु, मम नेत्रं सम्यक् नास्ति स्वीकरोतु। एकामेव मूलिकां ददाति, एकमूलिका प्रयोगः इत्युच्यते। तथा जीवने न भवति। सिंपल एग्जाम्पल अस्ति, एकमेव शर्ट सर्वस्य सम्भवति वा? न भवति। यस्य यस्य परिमाणं यादृशं यावदस्ति तादृशमेव शर्ट आवश्यकम्। अधिकारभेदः अस्ति। सर्वे शास्त्राधिकारिणः न सन्ति। शास्त्रभिन्नमार्गेण प्रतिपादनस्य आवश्यकता लोके अस्ति। तदर्थं महाभारतादिग्रन्थाः उत्पन्नाः। महाभारतग्रन्थः काव्यमिति ग्रन्थकारेण उक्तः। वेदः पंचमः वेदः इत्यादि वाक्यमिदं प्रशंसापरकं वाक्यं। स्वयं ग्रन्थकारः एतत् काव्यम् इत्युक्तवान्। कृतं मयेदं भगवन् काव्यं परमपूजितं ब्रह्माणं प्रति व्यासः उक्तवान्। महाभारतग्रन्थं पूर्णतया लिखित्वा ब्रह्माणं प्रदर्शयति। चतुर्मुख ब्रह्माया अस्ति तस्मै दर्शयति। कृतं मयेदं भगवन् काव्यं परमपूजितं। वेदं परम न काव्यं परमपूजितं। परमपूजितं काव्यं मया कृतम् इति वदति। तदा ब्रह्मा उक्तवान्, ओ बाल्यकालात् त्वया एकः वर्णः अपि मिथ्या न उक्तः, तस्मात् कारणात् सम्प्रति अपि त्वया कृतस्य ग्रन्थस्य काव्यम् इति नामकरणं त्वया कृतं खलु, तर्हि तत् काव्यमेव अस्ति इति ब्रह्मा कथयति। अयं वृत्तान्तः महाभारते अस्ति। भारतं पंचमो वेद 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 वेदः इत्यादि वाक्यं यदस्ति तद् वाक्यं प्रशंसापरकम्। किन्तु तत् ग्रन्थकारः एतत् काव्यम् इत्युक्तवान्, ग्रन्थानुग्राहकः अपि एतत् काव्यम् इत्युक्तवान्। महाभारतमपि काव्यं। महाभारते किं न लभ्यते? न्यायशास्त्र अद्वैतादिशास्त्राध्ययनेनापि तावज्ञानं प्राप्तुं न शक्यते। तावज्ञानं महाभारते अस्ति यच्च काव्यमिति प्रसिद्धम्। काव्यं महाभारतं नाम केवलं कौरवपाण्डवानां वृत्तान्तः अस्ति इति मा गणयतु। तथा नास्ति। कौरवपाण्डवानां वृत्तान्तः अस्माकं बैक्बोन् अस्ति खलु अत्र, तथैव अस्ति महाभारतग्रन्थे। बॉडी भिन्नमेव अस्ति। तत् काव्यं, रामायणं काव्यं। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। वेदवेद्यः परमः पुरुषः नारायणः यः अस्ति, वेदवेद्यः वेदैः परमार्थरूपेण प्रतिपाद्यमानः परमात्मा भगवान् यः अस्ति,
सः दशरथस्य पुत्ररूपेण यदा उत्पन्नः, श्रीरामरूपेण यदा सञ्जातः, तदा वेदः यः अस्ति सः प्राचेतसस्य मुखात्, वाल्मीकेः मुखात् रामायणरूपेण आविर्भूतः। पश्यतु, वेदः रामायणरूपेण निष्पन्नः। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। महाभारतं रामायणं चेति महत् एतत् काव्यद्वयं। ततः अन्यानि काव्यानि व्युत्पन्नानि, रामायणं महाभारतं च। वेदान्त संप्रदाये अपि प्रस्थानत्रयमित्युच्यते खलु। प्रस्थानत्रयमित्युच्यते। उपनिषत्प्रस्थानमित्यस्ति, सूत्रप्रस्थानमस्ति, ब्रह्मसूत्रप्रस्थानमस्ति, तत् गीताप्रस्थानं। गीता कुत्र अस्ति? महाभारते अस्ति। महाभारतं किं? काव्यम्। महाभारतस्यैव प्रोजेक्ट् भवति भगवद्गीता। उपनिषदां ब्रह्मसूत्राणाम् अपि सारसंग्रहः, अत्यन्तं सारभागः भगवद्गीता। भगवद्गीता महाभारते अन्तर्भूता। महाभारतं काव्यम्। कीदृशं महाभारतं? भाति सर्वेषु वेदेषु रतिः सर्वेषु जन्तुषु तरणं सर्वतीर्थानां तेन भारतमुच्यते इति महाभारते उच्यते। भाति सर्वेषु वेदेषु, भाकारः अस्ति खलु, भाति सर्वेषु वेदेषु रतिः सर्वेषु जन्तुषु, रकारः लब्धः, तरणं सर्वतीर्थानां तेन भारतमुच्यते। महाभारतमपि काव्यं, रामायणमपि काव्यं। ततः अत्यन्तं जीवनबोधः लभ्यते। बोधः केवलं पुरुषार्थमय, धर्म अर्थ काम मोक्षेषु एव प्रतिपादनं तत्र लभ्यते। तत् काव्यादेव भवति। शास्त्राध्ययनं सामान्याः कर्तुं न पारयन्ति। कथं कुर्वन्ति? पश्यन्तु, लोके सामान्याः अपि जीवनविवेकं सम्यक् प्राप्तवन्तः। कथं प्राप्तवन्तः? रामायणादिकथाद्वारा प्राप्तवन्तः। ग्रामीणप्रदेशे तथैव खलु शास्त्रग्रन्थाः सन्ति न सन्ति। रामायणमहाभारतादि कथाभिरेव भारतीयसंस्कृतेः स्पष्टज्ञानं प्राप्तवन्तः सामान्याः जनाः। तस्मात् काव्याधिकारिणः भिन्नाः, पुनः ते एव अधिकाः जगति। तेषां कृते काव्यमावश्यकं। तस्मात् काव्यस्य प्रयोजनं तथैव भवति, रामादिवत् प्रवर्तितव्यं न रावणादिवत् इति। कृत्याकृत्य प्रवृत्ति निवृत्त्युपदेशद्वारेण सुप्रतीता एव। कृत्यं नाम कर्तव्यम्, अकृत्यं नाम कर्तुम् अयोग्यम्, अकर्तव्यम्। तत्र प्रवृत्तिः निवृत्तिः, कृत्ये प्रवृत्तिः, कर्तव्ये प्रवृत्तिः, अकर्तव्यात् निवृत्तिः। एतदित्थं कर्तव्यं, तत् न कर्तव्यम्। कृत्याकृत्य प्रवृत्ति निवृत्ति उपदेशः। कर्तव्ये प्रवृत्तिः, अकर्तव्यात् निवृत्तिः, निवारणम्। यत् कर्तुं योग्यं नास्ति ततः निवारणम्। एतत् मा करोतु, सत्यं वद, असत्यं मा वद। असत्यतः निवारणं, सत्ये प्रवर्तनम्। कृत्याकृत्य प्रवृत्ति निवृत्ति उपदेशद्वारेण सुप्रतीता एव, स्पष्टतया ज्ञाता एव अस्ति। का अस्ति?
पुरुषार्थफलप्राप्ति लोके स्पष्टतया ज्ञाता एव अस्ति जनैः, सुप्रतीता एव। हरे कृष्ण।